नमः। अद्य वयं इयत्ता 10वी कक्षायाः सुगमसंस्कृतम् इति भागे चित्रपदकोशस्य अध्ययनं कुर्मः। चित्रपदकोशः नाम चित्राणां कोशः, चित्राणां संग्रहः। पद नाम शब्दः, चित्रपदकोशः नाम चित्राणां नामानि यत्र सन्ति सः कोशः, चित्रपदकोशः। अधुना उपयुक्तवस्तूनि। एतदस्ति पिहितपत्रम्। पिहितपत्रम्, पिहितं नाम क्लोज, बंद। It is called envelope. Next one is योजिनी। योजिनी, अत्र इ इति दीर्घ इकारान्त अस्ति। योजिनी, योजिनी means stapler. The next picture is संदंशः। संदंशः, सन्न अत्र हलन्त लिखितमस्ति, तस्य उच्चारणं भवति संदंशः, संदंशः। संदंशः means paper clip. The next picture is संचिका। संचिका, अत्र ञ इति अनुनासिकम् अस्ति, अतः तस्य उच्चारणं संचिका इति भवति। संचिका, स इत्यस्य उपरि अत्र अनुस्वारं नास्ति। संचिका, संचिका means file. The next picture is मृदु मुद्रा। मृदु मुद्रा means rubber stamp. मृदु मुद्रा, rubber stamp. Then next मूल्याङ्कः। मू दीर्घ उकारान्त शब्दः, मूल्याङ्कः। अङ्कः, अत्र अङ् इति अनुनासिकः अस्ति, क वर्गस्य अनुनासिकम्। मूल्याङ्कः, मूल्याङ्कः। मूल्याङ्कः means postal ticket, postal stamp. Next picture is रन्ध्रिका। रन्ध्रिका, रस्वैकारान्त शब्दः अस्ति, न हलन्त अस्ति। रन्ध्रिका, रन्ध्रिका, रन्ध्र, रन्ध्र means hole, या रन्ध्रं करोति सा रन्ध्रिका। punching machine means punching machine. The next word is सांद्रमुद्रिका। सांद्रमुद्रिका, सांद्रमुद्रिका means compact disc, CD, सांद्रमुद्रिका। अधुना एतस्याः अधिकम् उपयोगं न भवति। तदनन्तरमस्ति संश्लेषपट्टिका। संश्लेषपट्टिका, संश्लेषपट्टिका means सेलोटेप। The next picture is विद्युत् कोशः। कोशः नाम सञ्चयस्थानम्, यत्र विद्युत् सञ्चयः भवति तं वदति विद्युत् कोशः। विद्युत् कोशः means battery or cell. The next picture is स्मृतिशलाका। स्मृतिशलाका, स्मृतिशलाका means pen drive. The next picture is तंत्री। तंत्री, तंत्री means wire. Next picture is दृश्यफलकम्। दृश्यफलकम्, दृश्यफलकम् means monitor. दृश्यफलकम्. The next picture is अक्षरफलकम्। अक्षरफलकम् means keyboard. The next picture is पाथेयपात्रम्। पाथेयपात्रम् means tiffin. The next picture is वस्त्रसूचीः। वस्त्रसूचीः, अत्र स इति दीर्घ उकारान्त शब्दः। वस्त्रसूचीः means safety pin. अधुना वयम् उपयुक्तवस्तूनि विषये पठितवन्तः। अधुना वस्त्राणि। उरुकम्, उरुकम् means trouser.
Then next one is ardhorukam. Ardhorukam means half pant. Then next word is yutakam. Yutakam परस्पोकारान्त शब्द अस्ति, महलन्त अस्ति. Yutakam. Yutakam नाम shirt. Then next picture is पादस्यूतः. पादस्यूतः अत्र एतत् दीर्घ उकारान्त शब्दः पादस्यूतः. पादस्यूतः means socks. पादस्यूतः means socks. The next picture is धौतवस्त्रम. धौतवस्त्रम the neuter noun. धौतवस्त्रम means धोती. The next one is shatika. Shatika. Shatika means sari. The next one is rankavam. छात्राः अत्र उच्चारणभेदः अस्ति, किञ्चित् अवगच्छन्तु. राङ्कवम् अत्र बालकाः प्रमादं कुर्वन्ति. यहाँ पे बच्चे गलती करते हैं. एतत् अनुनासिकम् अस्ति. राङ्कवम्. राङ्कवम्. पुनरेकवारं राङ्कवम्. राङ्कवम् means shawl. राङ्कवम् means shawl. The next picture is स्वेदकः. स्वेदकः. स्वेदकः means sweater. अधुना अग्रे गत्वा वयं खाद्यपदार्थानाम् अध्ययनं कुर्मः. खाद्यपदार्थाः. खाद्यपदार्थाः means eatables. The next picture is rotika. Rotika. Rotika means roti, chapati. Then next word is shakam. Shakam. Shakam means vegetables, sabzi. Shakam. The next picture is सूपः. सूपः अत्र स इति दीर्घ उकारान्त शब्दः अवगच्छन्तु. सूपः. सूपः. The next picture is अवलेहः. अवलेहः. अवलेह means pickle, लोणचे. The next picture is parpatam. Parpatam. Parpatam means papad. Parpatam. The next picture is odanam. Odanam. Odanam means rice. Rice. Odanam. Agri gatva payasam. Payasam. Payasam means kheer. Payasam. Next picture is कुण्डलिका. एतस्य लेखनमपि पश्यन्तु छात्राः. एतत् कथं लिखितमस्ति? कुण्डलिका. न अत्र जोडशब्दः. कुण्डलिका. कुण्डलिका मीन्स् जलेबी. अधुना वयं रुचिनां विषये पठामः. रुचिनां विषये पठामः. रुचि इति शब्दस्य बहुवचनमस्ति. रुचयः. रुचयः. तथा तिन्त्रिणी आम्ला. तिन्त्रिणी आम्ला. तिन्त्रिणी means tamarind. Tintrini means tamarind. And its taste is sour. S-O-U-R. Sour. Okay. Tintrini amla. The next picture is marichika. दीर्घविलण्टी अस्ति. मरीचिका. मरीचिका नाम चिली, मिर्ची. मरीचिका. मरीचिकायाः रुचि कथमस्ति? कटुः. मरीचिका कटुः. कटुः नाम hot, tikhot. Next picture is carvellam. Carvellam. Carvellam means bitter gourd. Bitter gourd. Carvellam. तस्य रुचि कथमस्ति? तिक्तम. तिक्तम नाम बिटर. तिक्तम नाम बिटर. अत्र पश्यन्तु मित्राः. अत्र किञ्चित् प्रमादं भवितुं शक्यते. यथा मरीचिका कटुः. वयं चिन्तयामः कार्वेल्लं कटुः इति. न, मरीचिका एव कटुः. कटुः मीन्स हॉट, तिखट. कार्वेल्लं तिक्तम. तिक्तम मीन्स कडू, bitter. The next one is amlakam.
आम्लकम कषायम, आम्लकम कषायम. Kashayam means astringent. Kashayam means astringent, means turd. The next letter is sharkara. Sharkara. Sharkara means sugar. Madura. Sharkara Madura. शर्करायाः रुचिः कथम् अस्ति? शर्करा मधुरा अस्ति. शर्करा मधुरा. Saindhavam. Saindhavam means salt. And its taste is lavanam, salty. Saindhavam lavanam. Saindhavam lavanam. अधुना वयं क्रियाणां विषये अध्ययनं कुर्मः. क्रियाः means actions word. स्थगयति. स्थगयति. स्थगयति means stop. थांबविणे. Stop. थांबविणे. पीदधाति. पीदधाति means close. बंद करणे. Close. बंद करणे. उद्घाटयति. उद्घाटयति. उद्घाटयति नाम उद्घाटनं करोति. Open. Open. Then next picture is निमीलयति. निमीलयति. अत्र मी इति दीर्घैकारान्त शब्दः. मी इति दीर्घैकारान्त शब्दः. निमीलयति means close. Close your eyes. एवं प्रकारेण. निमीलयति. नेत्राणि निमीलयतु. एवं प्रकारे. ज्वालयति. ज्वालयति means lights. प्रकाशित करणे. ज्वालयति. The next picture is निर्वापयति. निर्वापयति means blows out. विझविणे. निर्वापनं करोति. निर्वापयति. ददाति oblique यच्छति. ददाति यच्छति means to gives. देने. gives. देने. Next picture is गृह्णाति. गृह्णाति means takes, accepts, स्वीकारणे. गृह्णाति. The next picture is माति. Picture is माति. माति means measures. मोजणे. मोजमाप करणे. माति. The next picture is अन्विष्यति. अन्विष्यति means searches. Search करने means खोजना. The next picture is परीक्षते इति दीर्घैकारान्त शब्दः. परीक्षते. रि अत्र दीर्घैकारान्त शब्दः अस्ति. र परीक्षते. परीक्षते means observe. परीक्षण करना. The next चिनोति. चिनोति means collects. निगडने. वेचणे. Next picture is पेशयते. पेशयते. पेशयते means मळणे. The next letter is वेल्लयति. वेल्लयति means rolls किंवा flattens. रोल तयार करणे. flattens करणे. The next is भर्जयति. भर्जयति means roast. भाजने. The next परिवेशयति. क्षम्यतां. परिवेशयति. अत्र दीर्घैकारः अस्ति. ह्रस्वैकारः अस्ति. अतः परिवेशयति. परिवेषणं करोति. परिवेशयति नाम to serve. वाढणे. Then next one is संकलयति. संकलयति means add, addition. Addition. वयं जानीमः. Addition means संकलयति. Then next is व्यवकलयति. व्यवकलयति. व्यवकलयति means minus action. Means subtracts. Subtraction हम जिसको बोलते हैं. वजाबाकी करणे. Then next गुणयति. गुणयति. गुणयति means multiply.
multiplication. And next one is bhajayati. Bhajayati means